नमस्कार साथियों, जैसा कि आप सभी को विदित है, आज शरद नवरात्रि का दूसरा दिन है। तो आइए श्री राम रक्षा स्तोत्र के जाप के साथ आज का पाठ शुरू करते हैं। धन्यवाद। श्री राम रक्षा स्तोत्र पाठ। अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुद्ध कौशिक ऋषि श्री सीता रामचंद्रो देवता अनुष्टुप छंद सीता शक्ति श्रीमान हनुमान कीलकम श्री रामचंद्र प्रत्यर्थे श्री राम रक्षा स्तोत्र जपे विनियोग। ध्यानम ध्यायेदा जानुबाहुं धृत सरधनुषं पद्मासनस्थं पीतं वासो वसानं नवकमलस्पर्धि नेत्रं प्रसन्नं वामाङ्क सीता मुख कमल मिल्यलोचनं नीर्धावं नानालंकार दीप्तं ददत्मुरुजटामण्डलं रामचंद्रं। स्तोत्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् अक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितोण धनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभुं। राम रक्षां पठित प्राज्ञः पापाग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथ आत्मजः। कौसल्येयो दृशौ पातो विश्वामित्र प्रिय श्रुति ग्रहण प्रातु मक्त्राता मुखम सौमित्री वत्सल जिह्वयं विद्यानिधि पातु कंठम भरत वंदितः स्कंधौ दिव्ययुधः पातु भुजौ भग्नेश करो सीतापति पातु हृदयं जामदग्न जित मध्यम पातु खरध्वंसी नाभिं जाम्बवदासरः सुग्रीवेशः कटिपातु स्कथनी हनुमत प्रभु रु रघुत्तमः पातु रक्षः कुल विनाशकृत जानुनी सेतु कृत पातु जंगे दशमुखांतकः पादौ विभीषण श्रीधः पातु रामो अखिलं वपुः। एतां राम बलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजय विनय भवेत्। पाताल भूत लव्योम चारणश्च ब्रह्मचारणः न दृष्टुमपि सप्तास्ते रक्षितं राम नामभिः। रामेति रामभद्रेति रामचंद्रेति वा स्मरन् नरो न लिप्यते पापन मुक्ति मुक्तिं च विन्दति। जगज्जयी त्रैक मंत्रेण राम नाम्नाभिरक्षितं यः कंठे धारितस्य करस्था सर्वसिद्ध्यः। वज्र पंज रणामेदं यो राम कवचं स्मरेत् अव्याहताज्यः सर्वत्र लभते जयमंगलम्। आदिष्टवान्यथा स्वप्ने राम रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुद्ध कौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमानस नः प्रभु। तरुणौ रूप समन्वौ सुकुमारो महाबलौ पुण्डरीक विशालाक्षो चीरकृष्णा जनाम्बरौ फल मूलासनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यतौ भ्रातरौ राम लक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायतां नो रघुत्तमौ। आत् सद् धनुषा विषु सप्रेषा वक्ष यासु गणिसं संगनौ रक्षणाय मम राम लक्ष्मणा वक्रतः पथि सदैव गच्छतां। संदधः कवची खड्गी चाप बाणधरो युवा गच्छण मनोरथानश्च रामः पातु स लक्ष्मणः। रामो दशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्ण कौसल्य यो रघुत्तमः। वेदांत वेद्यो यज्ञेश प्राण पुरुषोत्तमः जानकी वल्लभः श्रीमान परमेय पराक्रमः। इत्येतानि जपनित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यान् ते संसारिणो नरः। रामं लक्ष्मण पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीतया पते नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणम भव राम राम। श्री रामचंद्र चरणों मनसा स्मरामि श्री रामचंद्र चरणों वत्सा गृह्णामि श्री रामचंद्र चरणों शिरसा नमामि श्री रामचंद्र चरणों शरणम प्रपद्ये। माता रामो मत पिता रामचंद्र है स्वामी रामो मत्सखा रामचंद्र है सर्वस्वं मे रामचंद्रो दयालुर नान्यम जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मातृ तं वंदे रघुनंदनम। लोकाभिरामं रण रंगधीरं राजीव नेत्रं रघुवंशनाथं कारुण्य रूपं करुणाकरं तं श्रीरामचंद्रं शरणं प्रपद्ये। मनोजवं मारुतल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आभय कविता शाखां वंदे वाल्मीकि कोकिलम्। आपदां पहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानां सुख संपदां भर्जनं भवबीजानाम् अर्जनं सुख संपदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेण विहता निशाचर चमु रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासो असम्यहं। रामे चित्रय सदा भवतु मे भो राम माधुर्वर। राम रामेति रामेति रमे रामे मनोरमे सहस्रां तुल्यं राम नाम वरानने। ध्यायेदा जानुबाहुं धृतसरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलस्पर्धि नेत्रं प्रसन्नं वामाङ्क्रूढ सीतामुखकमलमिल्यलोचनं नीरदाभं नानालङ्कारदीप्तं ददत्मुरुजटामण्डलं रामचन्द्रं। स्तोत्रं चरितं रघुनाथस्य सप्तकोटिप्रवस्त्रम् एकैकम् अक्षरं पुंसां महापातकनाशनं। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं साहसीतूर्णधनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभुं। राम रक्षां पठेत् प्राज्ञः पापाग्निं सर्वकामदां शिरो मे राघवे पातु फलं दशरथ आत्मजः। कौसल्ये यो दृशौ पातु विश्वामित्र परिह श्रुति ग्रहणं प्रातु मक्त्राता मुखं सौमित्री वत्सलः। जिह्वायां विद्यानिधि पातु कंठं भरतवन्दितः। स्कन्दौ दिव्यहृदय पातु भुजौ भग्नेशकारमुखः। करौ सीतापति पातु हृदयं जामदग्नः। मध्यं पातु खरध्वंसी नाभिं जाम्बवदासरः। सुग्रीवेश कटि पातु स्थनि हनुमत प्रभु उरु रघुत्तम पातु रक्ष कुल विनाशकृत। जानुनी सेतुकृत पातु जंगे दस मुखांतक पादो विभीषण श्रीधय पातु रामो अखिलम वपुः। एतां राम बलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजयी विनयी भवेत्। पाताल भूत लव्योम चारणस ब्रह्मचारिणः न दुष्टुमपि सतास्य रक्षितं राम नामभि। रामेति रामभद्रेति रामचंद्रेति वा स्मरन् नरो न लिप्यते पापन मुक्ति मुक्तिं च विन्दति। जगज्जयी त्रैक मंत्रेण राम नाम्नाभिरक्षितं यः कंठे धारितस्य करस्था सर्वसिद्ध्यः। वज्र पंज रणामेदं यो राम कवचं स्मृत अव्याहताज्यः सर्वत्र लभते जय मंगलम। आदिष्टवान्यथा स्वप्ने राम रक्षामिमां हरय तथा लिखितवान् प्रातः प्रबुद्धो बुद्ध कौशिकः। आरामे कल्पवृक्षाणां रामे सकलापदाम् अभिरामस्त्रीलोकानां रामः श्रीमानस नः प्रभु। तन्नो रूप समन्वौ सुकुमारो महाबलो पुंडरीक विशालाक्षौ चीर कृष्णाजिनाम्बरौ फल मूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्य तौ भ्रातरौ राम लक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुल निहन्तारौ तरायतां नो रघुत्तमौ आत्सज धनुषा विशु सपृषा वक्ष यासु गणेशं संगनौ। रक्षणाय मम राम लक्ष्मणा वक्रत पथि सदैव गच्छतां सन्ददय कवची खड्गी चाप बाणधरो युवा गच्छण मनोरथानश्च रामः पातु स लक्ष्मणः। रामो दशरथी शूरो लक्ष्मणानुचरो बलि काकुत्स्थः पुरुष पूर्ण कौशल्ये यो ध्रुवोत्तम वेदांत वेद्यो यज्ञेश प्राण पुरुषोत्तम जानकी वल्लभ श्रीमान प्रमेय पराक्रम। इत्येतानि च प्रणत्यं मद्भक्तश्रद्धान्वितः अश्वमेधाधिकं पुण्यं सम्पराप्नोति संशयः। रामं दुर्वदलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामविर्दिव्यान्ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं तद्दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्री रामचंद्र चरणौ मनसा स्मरामि श्री रामचंद्र चरणौ वत्सा गृह्णामि श्री रामचंद्र चरणौ शिरसा नमामि श्री रामचंद्र चरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्र है स्वामी रामो मत्सखा रामचंद्र है सर्वस्व में रामचंद्रो दयालुर नान्यम जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मार्तर्यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचंद्रं शरणं प्रपद्ये। मनोजवं मारुतल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। आपदां पहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे रामेण मीयता निशाचर चमु रामाय तस्मै नमः। रामानासि परायणं परतरं रामस्य दासोऽसम्यहं। रामे चितले सदा भवतु मे भो राम माधुध्वर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तुल्यं राम नाम वरानने। ध्यायेदा जानुभावं धृत सर धनुषं बद्ध पद्मासनस्थं पीतं वासो वसानं नवकमल स्पर्धि नेत्रं प्रसन्नं वामांक रूढ़ सीतामुख कमल मिले लोचनं नीरदाभं नानालंकार दीप्तं ददत्मुरुजटामण्डलं रामचंद्रं। स्तोत्रं चरितं रघुनाथस्य शतकोटि प्रवस्त्रम् एकैकम् अक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पल श्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितूर्ण धनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु। माविर्भूतमजं विभुं राम रक्षां पठित प्राज्ञा पापाग्निं सर्वकामदं शिरो में राघवे पातु भालं दशरथ आत्मजः। कौसल्य यो दशौ पातु विश्वामित्र प्रह श्रुति घ्राणं पातु मक्ताता मुखं सौमित्री वत्सलः जिह्वायां विद्यानिधि पातु कंठं भरत वंदितः स्कंदौ दिवायुधः पातु भुजौ भग्नेशकारमुखः करो सीतापति पातु हृदयं जामदग्न जित मध्यम पातु खरदौंसी नाभ्यं जाम्बुवदाश्रयः सुग्रीवेश कटि पातु थनि हनुमत प्रभु उरु रघुत्तम पातु रक्षकुल विनाशकृत जानुनी सेतुकृत पातु जंगे दशमुखांतक पादो विभीषण श्रीधः पातु रामो अखिलं वपुः। एतां राम बलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजय विनय भवेत्। पाताल भूत लव्योम चारणस ब्रह्मचारणः न दृष्टुमपि शक्तास्ते रक्षितं राम नामभि रामेति रामभद्रेति रामचंद्रेति वा स्मरण नारो न लिप्यते पापर मुक्ति मुक्तिं च विन्दति। जगज्जयी त्रैक मंत्रेण राम नाम्ना विरक्षितं यः कंठे धारितस्य करसा सर्वसिद्ध्यः। वज्र पंजरणामेदं यो राम कवचं स्मृत अव्याहता जय सर्वत्र लभते जय मंगलम। आदिष्टवान्ता स्वप्ने राम रक्षामिमां हरे तथा लिखितवान् प्रातः प्रबुद्ध बुद्ध कौशिकः आरामे कल्प वृक्षाणां रामे सकलापदाम अभिरामस्त्रिलोकानां रामे श्रीमानस नह प्रभु। तन्नो रूप समन पौ सुकुमारो महाबलो पुंडरीक विशालाक्षो चीरकृष्णा जनाम्बरौ फल मूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथ सेतौ भ्रातरौ राम लक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्व अनुस्मतां रक्षः कुल निहंतारौ त्रायतां नो रघुत्तमौ। आप सज धनुषा विशु सपृषा वक्ष यासु गणिशंग संगणौ रक्षणाय मम राम लक्ष्मण अवगत पति सदैव गच्छतां सददय कवची खड्गी चाप बाणधरो युवा गच्छण मनोरथानश्च राम है पातु स लक्ष्मण रामो दशरथि सूरो लक्ष्मणानुचरो बलि काकुत्स्थय पुरुष पूर्ण कौशल्ये यो रघुत्तम वेदांत वेद्यो यजेश प्राण पुरुषोत्तम में जानकी वल्लभ श्रीमान प्रमेय पराक्रम है। इत्येतानि च नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्बदल श्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभृद्दिव्यन्ते संसारिणो नरः। रामं लक्ष्मण पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रामनारायण। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणं भव राम राम। श्री रामचंद्र चरणों विंसा सम्रामि श्री रामचंद्र चरणों वत्सा गिरणामि श्री रामचंद्र चरणों शिरसा नमामि श्री रामचंद्र चरणों शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्र स्वामी रामो मत्सखा रामचंद्र सर्व स्वयं मे रामचंद्रो दयालु नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मार्त यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचंद्रं शरणं प्रपद्ये। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमत्तं वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम् आपदां पहरदारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानाम् अर्जनं सुखसंपदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे रामेण विहत निशाचर चमु रामाय तस्मै नमः। रामनास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चितले सदा भवतु मे भोः राम आदुद्वर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तुल्यं राम नाम वरानने। ध्यानं ध्यायता जानुभावं धृत्सर्धनुसं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलस्पर्धी नेत्रं प्रसन्नं वामं क्रूरसीतामुखकमलवल्यलोचनं नीर्दाभं नानालङ्कारदीप्तं दत्तमुरुजटामण्डलं रामचन्द्रं। स्तोत्रं चरितं रघुनाथस्य सप्तकोटिप्रवस्त्रम् एकैकम् अक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितूर्णधनुर्बाणपाणिं रक्तं चरान्तकं स्वलीलया जगत्त्रातु माविर्भूतमजं विभुं। राम रक्षां पठित प्राज्ञा पापाग्निं सर्वकामदं शिरो मे राघवे पातु भालं दशरथ आत्मजः। कौसल्ये यो दृशौ पातु विश्वामित्र प्रिय श्रुति ग्रहणं प्रातु मक्ताता मुखं सौमित्री वत्सलः जिह्वायां विद्यानिधि पातु कंठं भरतवन्दितः स्कन्दौ दिव्ययुधः पातु भुजौ भग्नेशकारमुखः करो सीतापति पातु हृदयं जामदग्न जित मध्यम पातु खरदंसी नाभिं जाम्बवदाश्रयः सुग्रीवेश कटि पातु स्थनि हनुमत प्रभु उरु रघुत्तमे पातु रक्षकुल विनाशकृत जानुनी सेतुकृत पातु जंगे दशमुखान्तकः पातु विभीषण श्रीधर पातु रामो अखिलं वपुः। एतां राम बलोपेतं रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजयी विनय भवेत्। पाताल भूत। लव्योमचारणश्च ब्रह्मचारणः न द्रष्टुमपि शक्तास्ते रक्षितं राम नामभि। रामेति रामभद्रेति रामचंद्रेति वा स्मरन् नरो न लिप्यते पापर मुक्तिं च विन्दति। जगज्जयत्रैक मंत्रेण राम नाम विरक्षितं यः कंठे धारितस्य करस्था सर्वसिद्धिः। वज्र पंजरणामेदं यो राम कवचं समृत अव्याहताज्य सर्वत्र लभते जय मंगलम। आदिष्टवान् यथा स्वप्ने राम रक्षाम इमाम हरय तथा लिखितवान् प्रातः प्रबुद्ध बुद्ध कौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम अविरामस्त्रिलोकानां रामः श्रीमानस नः प्रभु। तरुणौ रूप समन्पौ सुकुमारो महाबलो पुंडरीक विशालाक्षौ चीरकृष्णाजनाम्बरौ फल मूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यतौ भ्रातरौ राम लक्ष्मणौ शरणौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षय कुलनिहन्तारौ त्रायतां नो रघुत्तमौ। आत्सद्धनुषा विशुसप्रेषा वक्ष यासु कणिशं संगिनौ रक्षणाय मम राम लक्ष्मण वक्रतः पथि सदैव गच्छतां। सददय कवची खड्गी चाप बाणधरो युवा गच्छण मनोरथानश्च रामः पातु स लक्ष्मणः। रामो दशरथी शूरो लक्ष्मणानुचरो बलि काकुत्स्थः पुरुषः पूर्ण कौशल्ये यो रघुत्तमः। वेदांत वेद्यो यज्ञेश प्राण पुरुषोत्तम जानकी वल्लभ श्रीमान प्रमेय पराक्रम। इत्येतानि जमनत्तं मद्भक्तश्रद्धान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति संशयः। रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यन्ते संसारिणो नरः। रामं लक्ष्मण पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथ तनयं श्यामलं शान्तमूर्तिं वंदे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणम भव राम राम। श्री रामचंद्र चरणों मनसा स्मरामि श्री रामचंद्र चरणों वत्सा गृह्णामि श्री रामचंद्र चरणों शिरसा नमामि श्री रामचंद्र चरणों शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्र स्वामी रामो मत्सखा रामचंद्र सर्वस्वयं मे रामचंद्रो दयालुर नान्यं जाने न जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मातर्यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुतल्यवेगं जितेन्द्रियं बुद्धिमतं वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। आपदां पहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भविजनं अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे रामेण विहता निशाचरचमु रामाय तस्मै नमः। रामानास्ति प्राणं परतरं रामस्य दासो सम्यं रामे च तले सदा भवतु मे भो राम माधुद्वर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तुल्यं राम नाम वरानने। ध्यानं ध्यायता जानुभावं धृतसर्धनुषं पद्मपद्मासनस्थं पीतं वासुवसानं नवकमलस्पर्धि नेत्रं प्रसन्नं वामाङ्कुरूढ सीतामुखकमलमिल्यलोचनं नीरदावं नानालङ्कारदीपं दधत्मुरुजटामण्डलं रामचन्द्रं। स्तोत्रं चरितं रघुनाथस्य सप्तकोटिप्रवस्त्रम् एकैकम् अक्षरं पुंसां महापातकनाशनं। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितुं धनुर्बाणपाणिं नक्तं चरान्तकं स्वयलीलया जगत्त्रातु माविर्भूत मजं विभुं। राम रक्षां पठित पाग्य पापाग्नि सर्वकामदां शिरो मे राघव पातु भालं दशरथ आत्मजय। कौसल्ये युद्धसौ पातु विश्वामित्र प्रिया श्रुति ग्रहण पातु मुक्तरातं मुखं सौमित्रिवत्सलय जिह्वायां विद्यानिधि पातु कंठं भरतवन्दितः स्कन्धौ दिव्यहृदय पातु भुजौ भग्नेशकार्मुकः करो सीतापति पातु हृदं जामदग्न जितकट मध्यम पातु खड्डुंसि नाभिं जाम्बवदाश्रय। सुग्रीवे कटि पातु सुखनि हनुमत प्रभु उरु रघुत्तम पातु रक्षय कुल विनाशकृत जानुनी सेतुकृत पातु जंगे दशमुखान्तक पादो विभीषण श्रितः पातु रामो अखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृति पठे स चिरायु सुखी पुत्री विजयी नैव भवेत्। पाताल भूत लव्यं चारणस ब्रह्मचारणः न द्रष्टुमपि शक्तास्ते रक्षितं राम नामभिः। रामेति रामभद्रेति रामचंद्रेति वा स्मरन् नरो न लिप्यते पापर मुक्तिं च विन्दति। जगज्जयि त्रैकमन्त्रेण राम नाम्ना विरक्षितं यः कण्ठे धारितस्य करस्तः सर्वसिद्धिः। वज्र पंचरणावेदं यो राम कवचं स्मृत अव्याहताज्य सर्वत्र लभते जय मंगलम। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरय तथा लिखितवान् प्रातः प्रबुद्ध बुद्ध कौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमानस नः प्रभु। तरुणौ रूप समर्पो सुकुमारो महाबलो पुंडरीक विशालाक्षौ चीरकृष्णार्जुनाम्बरौ फलमूलासेनौ तान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यतौ भ्रातरौ राम लक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षय कुलनिहन्तारौ त्रायतां नो रघुत्तमो। आत्सज्ज धनुषा विशुसप्रेषा वक्ष यासु गणिशं संगनौ। रक्षणाय मम रामलक्ष्मणावकृत पथि सदैव गच्छतां। सददय कपची खड्गै चाप बाणधरो युवा गच्छन् मनोरथानश्च रामे पातु स लक्ष्मण। रामो राज दशरथी सूरो लक्ष्मणानुचरो बलि काकुत्स्थः पुरुष पूर्ण कौशल्य यो रघुत्तम वृद्ध वेदांत वेदो यज्ञ पुराण पुरुषोत्तम जानकी वल्लभ श्रीमान परमेय पराक्रम इत्येतानि च वनत्यं मद्भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादल श्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामवृद्धिव्यन्ते संसारिणो नराः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणं भव राम राम। श्री रामचंद्र चरणों मनसा संभ्रामि श्री रामचंद्र चरणों वत्सा गृह्णामि श्री रामचंद्र चरणों सरसा नमामि श्री रामचंद्र चरणों शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्र स्वामी रामो मत्सखा रामचंद्र सर्वस्वं मे रामचंद्रो दयालु नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मातृ तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतं वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मद्राक्षरम् आहृत्य कविता शाखां वन्दे वाल्मीकि कोकिलम् आपदां अपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवीजनम् अर्जनं सुखसम्पदां तर्जनं यमदूतनं राम रामेति गर्जनम्। रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेण विहता निशाचर समूह रामाय तस्मै नमः। रावणस्य पारायणं परतरं रामस्य दाससंज्ञं रामे चितलः सदा भवतु मे भो राम माधुद्वर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तुल्यं राम नाम वरानने। ध्यायेद जानुभां धृतसरधनुषं पद्मपद्मासनस्थं पीतं वासुवसानं नवकमलस्पर्धि नेत्रं प्रसन्नं वामाङ्क रूढ सीतामुखकमलमिल्यलोचनं नीलदावं नानालङ्कारदीप्तं ददत्मूजटमण्डलं रामचन्द्रं। स्तोत्रं चरितं रघुनाथस्य शतकोटिप्रवस्त्रम् एकैकम् अक्षरं पुंसां महापातकनाशनं। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं साहसितूर्णधनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभुं। राम रक्षां पठित्वा पग्निं सर्वकामदं शिरो मे राघवः पातु भालं दशरथ आत्मजः। कौसल्य यो दृशौ पातु विश्वामित्र प्रिय श्रुति ग्रहणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वायां विद्यानिधि पातु कंठं भरतवन्दितः स्कन्धौ दिव्यहृदय पातु भुजौ भग्नेशकारमुखः। करो सीतापति सीतापति पातु हृदं जामदगणजित् मध्यं पातु खर्दंसि नाभिं जाम्बुवदाश्रयः। सुग्रीवेश कटि पातु सुथनी हनुमत् प्रभु उरु रघुत्तम पातु रक्षः कुल विनाशकृत। जानुनी सेतु कृत पातु जंगे दशमुखान्तकः पादौ विभीषण हृदय पातु रामो अखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजयी विनयी भवेत्। पाताभूत लव्यों चारणस्य ब्रह्मचारिणः न दुष्टुमपि सप्तास्य रक्षितं राम नामभि। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिं च विन्दति। जगज्जयी त्रैकमन्त्रेण रामनाम्ना विरक्षितं यः कण्ठे धारतस्य करस्तः सर्वसिद्ध्यः। वज्र पंजरणामेदं यो राम कवचं स्मरेत् अव्याहताज्यः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान्यथा स्वप्ने राम रक्षां इमां हरे तथा लिखितवान् प्रातः प्रबुद्ध बुद्ध कौशिकः। आरामे कल्पवृक्षाणां विरामे सकलापदाम् अविरामस्त्रीलोकानां रामः श्रीमान स्नेह प्रभु। तरणौ रूप समर्पौ सुकुमारौ महाबलौ पुण्डरीकशालाक्षौ श्रीकृष्णाजिनाम्बरौ फलमूलासनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्य भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुस्मतां रक्षयकुलनिहन्तारौ त्रायतां नो रघुत्तमौ। धनुषा विशुषवक्ष यासु गणिशं संगणौ रक्षणाय मम राम लक्ष्मण भद्रतः पथि सदैव गच्छतां। सन्ददय कवची खड्गै चाप बाणधरो युवा गच्छन् मनोरथानश्च रामः पातु स लक्ष्मणः। रामो दशरथिः सूरो लक्ष्मणानुचरो बलिः काकुत्स्थः पुरुषः पूर्णः कौसल्ये यो रघुत्तमः वेदान्त वेदो यज्ञेश प्राणपुरुषोत्तमः जानकी वल्लभः श्रीमान प्रमेय पराक्रमः। इत्येतानि च वृत्तं मद्भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति निःसंशयः। रामं दूर्वादल श्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभृद्दिव्यन्ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्री रामचंद्र चरणों मनसा स्मरामि। श्री रामचंद्र चरणों वत्सा गृह्णामि। श्री रामचंद्र चरणों शिरसा नमामि। श्री रामचंद्र चरणों शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्र, स्वामी रामो मत्सखा रामचंद्र, सर्वस्वं मे रामचंद्रो दयालुर् नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मातृ यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचंद्रं शरणं प्रपद्ये। मनोजवं मारुतल्यवेगं जितेन्द्रियं बुद्धिमतं वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। आपदां अपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवभीजनाम् अर्जनं सुखसंपदां तर्जनं यमदूतनं राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे रामेण विहता निशाचर चमु रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलः सदा भवतु मे भो राम माधोद्वर। राम रामेति रामेति रमे रामे मनोरमे सहस्रं पुत्रं राम नाम वरानने। ध्यानं ध्यायेदा जानुभवं धृतसर्धनुषं पद्मपद्मासनस्थं पीतं वासोवसानं नवकमलस्पर्धि नित्यं प्रसन्नं वामं क्रूर सीतामुख कमलविलोचनं नीरदाभं नानालङ्कारदीप्तं दधत्मूर्जटामण्डलं श्रीरामचन्द्रं। स्तोत्रं चरितं रघुनाथस्य सप्तकोटिप्रवस्त्रम् एकैकम् अक्षरं पुंसां महापातकनाशनं। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटा मुकुटमण्डितं साहसितुं धनुर्बाणपाणिं नक्तं चरान्तकं शैलीला जगत्रातु माविर्भूतमजं विभुं। राम रक्षां पठेत् प्राज्ञ पवनीं सर्वकामदं शिरो मे राघवे पातु फलं दशरथ आत्मजः। कौसल्येयो दर्शौ पातु सौमित्रिप्रः श्रुति ग्रहणं पातु मस्तरतं मुखं सौमित्रिवत्सलः जिह्वां वेदानिधि पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकारमुखः करौ सीतापति पातु हृदयं जामदग्नः मध्यं पातु खरदंसि नाभिं जाम्बदस्रः। सुग्रीवेशे कटि पातु स्थनि हनुमत् प्रभु कुरु रघुत्तमः पातु रक्षय कुल विनाशकृत जानुनी सेतुकृत पातु जंगे दशमुखान्तकः पादौ विभीषण श्रीधः पातु रामो अखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजयी विनयी भवेत्। पाताल भूत लव्योम चारणस्य ब्रह्मचारण्य दृष्टुमपि सप्तास्ते रक्षितं राम नामवि। रामेति रामभद्रेति रामचंद्रेति वासमरण नरो न लिप्यते पापुर मुक्तिं मुक्तिं च विन्दति। जगज्जयी तिरैक मंत्रेण राम नाम न विरक्षितं यः कंठे धारितस्य करस्तः सर्वसिद्धिः। वज्र पंजरणामिदं यो राम कवचं स्मरेत् अव्याहताज्य सर्वत्र लभते जय मंगलम। आदिष्टवान्यथा स्वप्ने राम रक्षां हरे तथा लिखितवान् प्रातः प्रबुद्ध बुद्ध कौशिक। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमानस नः प्रभु। तरुणो रूप समर्पो सुकुमारो महाबलो पुंडरीक विशालाक्षौ चीर कृष्णाजिनाम्बरौ फल मूलासिनौ तान्तो तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्य तौ द्राहत्रौ राम लक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुल निहन्तारौ तरायतां नो रघुत्तमौ आत् सज् धनुषा विषु सप्रेषा वक्ष यासु गणेशं संज्ञनौ। रक्षणाय मम राम लक्ष्मण भद्रथ पथि सदैव गच्छतां सन्दते कवची खड्गै चाह बाणधरो युवा गच्छण महोत्थानश्च रामः पातु स लक्ष्मणः। रामो दशरथी शूरो लक्ष्मणो चरो बलि काकुत्स्थः पुरुषः पूर्ण कौसल्ये यो रघुत्तमः वेदांत वेदो यज्ञेश प्राण पुरुषोत्तमे जानकी वल्लभे श्रीमान प्रेमे पराक्रमः। इत्येतानि जपनित्यं मद्भक्तस्य ध्यानवितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति निःसंशयः। रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यं ते संसारिणो नराः। रामं लक्ष्मण पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणं भव राम राम। श्री रामचंद्र चरणों मनसा स्मरामि श्री रामचंद्र चरणों वत्सा गृह्णामि श्री रामचंद्र चरणों शिरसा नमामि श्री रामचंद्र चरणों शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्र स्वामी रामो मत्सखा रामचंद्र सर्वस्वयं मे रामचंद्रो दयालुर् नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणे यस्य वामे च जनकात्मजा पुरतो मातृ तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचंद्रं शरणं प्रपद्ये। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मुद्राक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। आपदां अपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवीजनम् अर्जनं सुखसंपदां तर्जनं यमदूतनं राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे रामेण विगत निशाचर चमु रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। राम रामे चितलः सदा भवतु मे भो राम माधोद्वर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम ततुल्यम राम नाम वरानने। ध्यायेद जानुभामधर सर धनुषं बत पद्मासनस्थं वा पीतं वासु वसानं नव कमल स्पर्धि।